छात्राः इति 25% अनन्तरं कालक्रमेण इति 25% अस्ति. तर्हि इदानीं प्रथमस्तरे स्मः. एतत् मिलित्वा कुर्मः. मतलब शृणोतु वदतु एवमेव आगच्छति. बहु सरलः अस्ति. अस्तु. रामः रावणं हन्ति. प्रथमप्रश्नः कः हन्ति. उत्तमं. द्वितीयप्रश्नः इदानीं हन्ति इति क्रियापदं तस्मात् कारणात् कम् इति अस्ति. खादति इति चिन्तयतु. रामः मोदकं खादति. तस्मिन् समये मोदकम् इति कारणात् किं खादति इति प्रश्नः भवति. किं खादति? मोदकं खादति. सम्यक्. अस्तु. एतत् एव टेक्निक् यत्र कुत्रापि स्थापयितुं शक्नुमः. समान सरलम् समानं भवति. बहु सरलं भवति. पश्यतु शृणोतु. तावदेव अस्माकं लक्ष्यं. यत्र कुत्रापि स्थापयतु. यत्र कुत्रापि स्थापयति टेक्निक् स्थापयति चेत् सर्वविधवाक्यानि बहु सरलः भवति. बहु सरलः भवति. इदानीम् एतत् आरम्भस्तरः. वयम् अन्तिमस्तरं प्रति गच्छामः. विल् टेक् सम्थिङ्ग् वेरि डिफिकल्ट्. अन्तिमस्तरं प्रति गच्छामः. पश्यतु तावत् सरलः भवति इति. भगवद्गीता श्लोकं स्वीकुर्मः. समान टेक्निक् तस्य उपरि स्थापयामः. सरल. अस्तु. इदानीं पश्यतु. एकः श्लोकः अस्ति भगवद्गीतायां. प्रथमश्लोकः सर्वे जानन्ति वा? आम् नाम. अस्तु, एकवारं वदामः. वदामि, अनुवदन्तु. धृतराष्ट्र उवाच. धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय किमकुर्वत सञ्जय. अस्तु, एतत् प्रथमश्लोकं धृतराष्ट्र उवाच इति अस्ति. इदानीं श्लोकं पश्यामः. प्रथमसोपानमस्ति एतादृशपदरूपेण द्रष्टव्यं. रामः रावणं हन्ति. पदं स्पष्टमस्ति खलु. पृथक् पृथक् पदानि सन्ति. अत्र किञ्चित् मिलित्वा धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः एतादृशमस्ति चेत् किञ्चित् भ्रमः जातः. सो प्रथमं किं कुर्मः? एतादृशं स्प्लिट् कुर्मः. सत्यं? सम्यक्. तद् प्रथमं कुर्मः. धर्मक्षेत्रे प्रथमपदं वदतु. धर्मक्षेत्रे द्वितीयपदं कुरुक्षेत्रे. सर्वे वदन्तु कुरुक्षेत्रे. सम्यक्. समवेताः समवेताः. उत्तमं. युयुत्सवः युयुत्सवः. सम्यक्. मामकाः मामकाः. पाण्डवाः पाण्डवाः. च च एव एव. पाण्डवाश्चैव इति पाण्डवाः प्लस् च प्लस् एव इति भवति. पाण्डवाः च एव. वदतु. पाण्डवाः पाण्डवाः च एव. किम् अकुर्वत इति किम्? अकुर्वत अकुर्वत. किम्? किम् अकुर्वत अकुर्वत. सञ्जय सञ्जय. इदानीं पदानि प्राप्तं. सम्यक्. इदानीं पदं के कानि कानि पदानि सन्ति इति वयं जानीमः. समान मेथड् अस्ति. रामः रावणं हन्ति. प्रथमं किम् आवश्यकम्? क्रियापदम् आवश्यकम्. अत्र क्रियापदं धर्मक्षेत्रे क्रियापदं वा? कुरुक्षेत्रे? समवेता? युयुत्सवः? मामकाः? पाण्डवाः? च एव. किम्? अकुर्वत. कुत्रापि फेमिलियारिटि अस्ति खलु. समान धातु अस्ति. कृ इति यथा महोदय उक्तवान्, कृ धातुतः भिन्नभिन्न रूपं पाणिनि किमपि किमपि मेजिक् कृतवान्, ततः कृ अकुर्वत इति आगतम्. किमर्थम् अकुर्वत इति अग्रे पश्यामः. परन्तु अस्माकं हिण्ट् आगतं खलु. अकुर्वत, ओके, क्रियापदं. सत्यं. गच्छन्ति, ओके, क्रियापदम्. अवगतं? नैनं चिन्तन्ति शस्त्राणि, चिन्तन्ति, क्रियापदम्. अवगतं? तावदेव आवश्यकम् अस्माकं कृते. अर्थं सर्वम् अनन्तरं पश्यामः. सम्यक्. इदानीं पश्यतु, अकुर्वत इति क्रियापदमस्ति. प्रथमप्रश्नः अत्र किं पृष्टवन्तः? कः हन्ति. सम्यक्. सम्यक्. इदानीं क्रियापदं किम्? जागृता भवतु. क्रियापदं किम्? सर्वे वदन्तु. क्रियापदं किम्? वदति चेत् पुनः आगच्छामि. अकुर्वत. इदानीं प्रथमप्रश्नः कः अकुर्वत. पृच्छतु. उत्तमम्. अत्र तु बहुवचनमस्ति. तस्मात् कारणात् के अकुर्वत इति प्रश्नः. तावदेव. के अकुर्वत? एकः न अकुर्वत, बहवः जनाः अकुर्वत. सम्यक्. पृच्छतु. उत्तमम्. अत्र एव उत्तरमस्ति. पाण्डवाः.
सम्यक् पाण्डवाः अकुर्वत अकुर्वत इत्युक्ते कृतवन्तः कार्यं करोति तथा तावदेव कार्यं करोति के अकुर्वत पाण्डवाः पुनः के अकुर्वत मामकाः पाण्डवाः च अकुर्वत च इत्युक्ते च एव अकुर्वत मामकः अर्थः किं मामकः मीन्स् वदामः उत्तमः प्रश्नः मामकः इत्युक्ते किं सम्यक् कः वदति एतत् सर्वं धृतराष्ट्र उवाच कः वदति धृतराष्ट्रः कः वदति हे सञ्जय इति वदति कः वदति कः वदति ओ एसि नास्ति अस्तु अस्मिन् शिबिरे केवलम् अस्तु नमस्ते क्षम्यतां पर्याप्तम् एतदेव आगच्छामः ओ एसि गाट् इट् ऐ गाट् अनन्तरं पश्यामः यत्र बहिरागच्छामः तदा आङ्ग्लं सर्वम् आगच्छति सम्यक् इदानीं के अकुर्वत पाण्डवाः अकुर्वत् पुनः के अकुर्वत मामकाः पाण्डवाः च अकुर्वत् इदानीं भवतः नाम किं महोदय अरविन्दः सम्यक् अरविन्दः मम जनः सः अपि संस्कृतम् इच्छति अहमपि संस्कृतम् इच्छामि सः मम जनः मम जनः इति तर्हि सः मामकः किमर्थम् अत्र एतदपि पश्यतु एकवारं वयं मनसि अनुवादं कुर्मः चेत् इदानीं पश्यतु चन्द्रः अस्ति शशि अस्ति शशि इति शब्दं स्वीकरोतु शशि इत्युक्ते किं चन्द्रः सम्यक् इदानीम् उदाहरणं वदामः शशि ईक्वल् टु मून् इति अहम् अवगच्छामि इति चिन्तयतु आजीवनं शशि ईक्वल् टु मून् इत्येव मम मनसि तिष्ठति तर्हि अग्रिम अहं संस्कृतेन सम्भाषणं कर्तुम् इच्छामि चेत् मम मनः कथं कार्यं करोति मून् ईक्वल् टु शशि कृत्वा एव सम्भाषणम् आगच्छति सत्यं तथा एव मनः कार्यं करोति तर्हि तथा कुर्वन्ति चेत् आजीवनं संस्कृतेन सम्भाषणं कर्तुं न साध्यमेव अस्माकं कार्यं किं मध्ये यः मिडल् मेन् अस्ति आङ्ग्लः इति यः अस्ति तस्य इति कुर्मः सः न आवश्यकमेव साक्षात् पश्यामः शृणुमः वदामः पर्याप्तं दोषः अस्ति चेत् चिन्ता एव मास्तु भवतः दोषं कुर्वन्ति चेत् तत् मम प्राब्लम् अस्ति भवतः प्राब्लम् नास्ति सम्यक् केवलं पश्यतु शृणोतु वदतु सम्यक् मामकाः सः मम जनः इदानीं श्रीकान्त् महोदय अस्ति श्रीकान्त् महोदय मम जनः सः अपि मामकः महोदय चक्रवर्ती महोदय अपि संस्कृतम् इच्छति सः अपि मामकः सरलम् अस्तु तदपि एकं यदि अहम् अनुवादं ये कृत्वा एव अवगच्छामि सम्यक् मातृभाषया अनुवादं करोतु आङ्ग्लभाषया न मातृभाषया अनुवादं करोतु सम्यक् भवति अस्तु मामकः मामकाः कः वदति धृतराष्ट्रः मामकाः इति सरलं तर्हि कौरवाः पाण्डवाः च किम् अकुर्वत् तावत् अभवत् मनसि धृतराष्ट्रः कं वदति सञ्जय तर्हि हे सञ्जय मामकाः पाण्डवाः च एव किं अकुर्वत् अवगतम् आम् न उत्तमम् इदानीं रेस्ट् आफ् इट् गच्छामः वदतु इदानीं हे सञ्जय सम्यक् इदानीं प्रश्नं पृच्छामः कुत्र इति प्रश्नः कुत्र सप्तककारः कुत्र इति प्रश्नः कुत्र कुरुक्षेत्रे आगच्छामि किञ्चित् समयं ददातु कुरुक्षेत्रे इति स्वीकुर्मः किमर्थं कुरुक्षेत्रे इति वदामि कुरुक्षेत्रे तर्हि इदानीं वाक्यं वदतु हे सञ्जय अवगतं पुनः वदतु मामकः हे सञ्जय
अवगतं वा आं न उत्तमम् इदानीं जागृता अस्ति सम्यक् पुनः इदानीम् एकम् उदाहरणं महोदय उक्तवान् सुन्दरः बालकः तत् उदाहरणम् उक्तवान् न अस्ति परन्तु सुन्दरः बालकः सुन्दरी बालिका सुन्दरं पुष्पं विशेषण विशेष्य पदविषये स उक्तवान् खलु समानमस्ति विशेषण विशेष्य इत्युक्ते किं तस्य एकस्मिन् शब्दं स्वीकरोतु तस्य कीदृशरूपम् अस्ति तस्य विशेषं तस्य वैशिष्ट्यविषये किं शब्दम् उपयुज्य तदपि समानरूपं स्वीकरोति तावदेव सुन्दरः बालकः परन्तु सुन्दरं पुष्पं सम्यक् इदानीं कुरुक्षेत्रे अकुर्वत कुरुक्षेत्रे इति पदमस्ति कीदृशकुरुक्षेत्रे धर्मक्षेत्रे कुरुक्षेत्रे कीदृश तस्य वैशिष्ट्यं लक्ष्यं किं कुरुक्षेत्रम् इति स्थलमस्ति तदेक धर्मक्षेत्रम् अस्ति तर्हि कुरुक्षेत्रे इति अभवत् तस्मात् कारणात् तर्हि कुत्र कुत्र अकुर्वत कुत्र अकुर्वत कीदृश कुरुक्षेत्रे अकुर्वत अकुर्वत सम्यक् इदानीं वाक्यं वदतु हे उत्तमं सरलं स्पष्टम् अवगतम् इदानीम् इतोपि किञ्चित् अग्रे गच्छामः युयुत्सवः इति प्रथमस्ति युयुत्सवः इत्युक्ते किं युयुत्सु युयुत्सवः इति बहुवचनं उत्तमं युयुत्सु इत्युक्ते यः युद्धं कर्तुम् इच्छति युद्धं कर्तुम् उद्युक्ता अस्ति इच्छति अहं युद्धं करोमि अहमेकः युयुत्सु अहं युद्धं कर्तुम् इच्छा अस्मि युद्धं कर्तुम् उद्युक्ता अस्मि बाणं स्वीकरोमि सिद्धः अस्मि अहं किं पाठम् इच्छामि वदतु वदन्तु अस्तु ज्ञातुम् इच्छामि एतत् कृतवन्तः वयं ज्ञातुं जिज्ञासा इति कृतवन्तः यथा पिपासा बुभुक्षा इति अस्ति तर्हि येषां ज्ञातुम् इच्छा अस्ति योद्धुम् इच्छन्ति ते युयुत्सु सः युयुत्सु बहुवचने युयुत्सवः तर्हि ज्ञातुं यः इच्छति सः जिज्ञासवः बहुवचने एकवचने जिज्ञासु एवमेव एवमेव दुर्योधन अनुजः नाम किं युयुत्सः तस्य नाम अपि युयुत्सुः अस्ति तद् भिन्नम् अस्ति भवतः नाम किं भवतः नाम किम् अरविन्दः इति नाम अस्ति अरविन्दस्य एकः अर्थमपि अस्ति खलु रामः इति नाम अस्ति मम नाम श्रीरामः अस्ति श्रीरामस्य एकः अर्थः अपि अस्ति अर्थं किं रमणीयः उत्तमं रमयति इति रामः इति तस्य नामस्य अर्थम् अस्ति तस्य शब्दस्य अर्थम् अस्ति अरविन्दस्य अपि अर्थः अस्ति वयं प्रातःकाले दृष्टवन्तः आमलपुष्पम् इति जानीमः वयं तु जानीमः तत्र जिज्ञासु जिज्ञासवः एवम् अस्ति तर्हि पठितुम् इच्छा किञ्चित् भिन्नम् अस्ति चिन्ता नास्ति यस्य पठितुम् इच्छा अस्ति पिपठिषुः बहुवचने पिपठिषवः इति अस्ति तादृशरूपम् अस्ति युयुत्सु युयुत्सवः इति यस्य युद्धं कर्तुम् इच्छा धन्यवादः यदि युद्धं कर्तुम् इच्छा अस्ति सः युयुत्सुः इदानीं युयुत्सु इति एकः एव युद्धं कर्तुम् आगतवान् वा तत्र के आगतवन्तः पाण्डवाः सन्ति कौरवाः सन्ति तर्हि युयुत्सवः इदानीं कीदृश मामकाः पाण्डवाः युयुत्सवः मामकाः पाण्डवाः अकुर्वत इदानीं वाक्यं वदतु हे इदानीम् एतत् उपयोग योजयतु हे सञ्जय हे सञ्जय युयुत्सवः मामकाः पाण्डवाः च एव
धर्मक्षेत्रे कुरुक्षेत्रे किम् अकुर्वत। केवलं युयुत्सवः अत्र तत्र अन्यत्र इति नास्ति। इदानीं संस्कृतवर्गार्थं वयम् आगतवन्तः खलु, संस्कृतवर्गार्थम् आगतवन्तः भास्करवर्गार्थम् आगतवन्तः, परन्तु भास्करवर्गे इदानीं 20 जनाः सन्ति। एकः एकस्मिन् प्रकोष्ठे अस्ति, अन्यः अन्यप्रकोष्ठे अस्ति, अन्यः अन्यप्रकोष्ठे अस्ति चेत् वर्गं प्रचलति वा? न प्रचलति। किं भवितव्यं? छात्राः समवेताः, एकस्मिन् प्रकोष्ठे समवेताः चेत् वर्गं प्रचलति। सत्यम्? इदानीं युयुत्सवः एकः कुरुक्षेत्रे अस्ति, अन्यः श्रीलङ्कामध्ये अस्ति, कथं युद्धं भवति? चर्चा अपि न भवति, दूरवाणी एव नासीत्, कथं युद्धं भवति? तर्हि एकस्मिन् स्थले आगतवन्तः, तर्हि समवेताः, समवेताः युयुत्सवः। इदानीं पुनः वाक्यं वदामः। समाप्तं श्लोकं। सम्यक्।